ओम नमः शिवाय ओम नमः शिवाय शिव महापुराणम सतरुद्र संगितायाम् अथैकत्रिनसोध्ययः भिक्षुवार्याह शिव अवतारः नंदीश्वर उवाच अथ वक्षे मुनिश्रेष्ठ शो दया विप्र नारी सन्देहंजकम आशीष नामना विदर्भ विषय धर्मात्मा धर्मत्मा सत्यशील महाश्व जनप्रिय तस्ा सुधर्मेण महि पाल तो मुने महां कालो विय सुखे निवधर्मता कदाचिस्तरास्थ साल्वैश्चि महान रो महान रो बभूवाथ बहुसैन्य बलोद्धत स विदर्भनृपा कृत् साधतुणम ऋण प्रनबल साल्वैर्हत दैवयोगता ग हते युद्धे साल्वैस्तो भयबूहला सैनिक शेषाच मंत्रि सह दुद्रुव अथ तहाराजी रात्र सपुर मुने संुद्धारिपुर्यतनादत् निर्गता शोक संतराज महिषी शनय प्राचीन दिशा यय दूर स्मरती स पदाभुज अथ प्रभाते सा राजी विमल सर अतीता दूरमध्वानं दया शङ्करस्य हि तत्रागत्य प्रिया राज्ञा सन्तप्ता सुकुमारिणी निवासार्थं सरस्तीरे छायावृक्षमुपाश्रयत् तत्र दैववशाद्रागी मुहूर्ते सद्गुणान् भिते असूततनयं दिव्यं सर्वलक्षणलक्षितम् अथ तज्जननी दैवा सरोवतीर्णापानार्थं ग्रस्ता ग्राह्येण पाथसि स सुतो जातमात्रस्तु क्षुत्पिपाशार्धितो भृशम् रुद च सरस्थिरे विनष्टपितृमातृकः तस्मिन् वने क्रन्दमाने जातमात्रे सुते मुने कृपान्वितो महेशो बोधन्तरयामि स रक्षकः प्रेरिता मनसा काचिदीशेन त्रासहारिणा अकस्मात् आगता तत्र भ्रमन्ति भैक्षजीवनी स एका स एकायनं बालं वहन्ति विधवा निजम् अनाथमेकं क्रन्दन्तं शिशुं तत्र ददर्शः सा दृष्ट्वा तत्र तं बालं वने निर्मनुजे मुने विस्मितातिद्विजस्त्रि सा चिञ्चित् हृदये बहु अहो सुमहदाश्चर्यमिदं दृष्टं मया धुना असम्भाव्यमकथ्यं च सर्वथा मनसा गिरा अच्छिन्नना विना लोयं रसायां केवलं शिशु शेते मातृभिहीनश्च क्रन्दस्तेजस्विनां वरः अस्य पितादया के न सन्तीसहायिन कारणम ही हो दैव हेहोद महत् न जाने कस्य पुत्रो यम से ज्ञात्र कोपी न अयता पृछा जन्मजाता च चरुणाईा मैनम इच्छा मैनम तु तो बालमौरसपुत्रवत् सम्प्रष्टुं नोत्सहे ज्ञात्वा कुलजन्मादिचास्य वै नन्दीश्वर उवाच इति सञ्चिन्त्यमानायां तस्यां विप्रभरस्त्रियां कृपां चकारमहतीं शङ्करो भक्तवत्सला दद्रिभिक्षुस्वरूपं हि महालीलो महेश्वरः सर्वथा भक्तसुहदो निरुक्सुखदो निरुपाधि स्वयं सदा तत्रा जगाम सहसा सह भिक्षु परमेशर येहवती दजस्त्री ज्ञातमीक्षति सा साख्यात प्रभो तामा तामहिप्रवणिता कुणा निधि भिक्षुवर्य उच चित्ते कुरु नो चितित्ते बालकं रक्षय सुपवित्रं सुपुत्रकं अनेना शिशुना श्रेया प्रापसेन चिरातर पुष्णीसीन महातेजस्वीन नं शिशु नंदीश्वर उवाच इुक्त तम भिक्षुस्व कूणा निधि सावनिता शंभुम प्रीत पक्षसाधर तो मे रक्षि बाक्षिष्यामी सुपुत्रवत् पोक्ष्यामिनात्र सन्देहो त्वमिहागतः तथापि ज्ञातुमिच्छामि विशेषेण तु तत्त्वतः कोऽयं कस्य सुतश्चायं कस्त्वमत्र समागतः <uspartan> मुहुर्मं समायाति ज्ञानं भिक्षुवरो प्रभो मुहर्मम समायाति ज्ञानं भिक्षुवरप्रभो त्वं शिवा करुणा सिन्धुस्तद्भक्तोऽयं शिशुपुरा केनचित्कर्मदोषेण सम्प्राप्तोऽयं दशामि मां तद्भुक्त्वा परमं श्रेया प्राप्स्यते त्वदनुग्रहात् त्वन्माययैव साहं वै विमोहिता आगता प्र प्रेषिता त्वत्तो यस्य रक्षणहेतुतः नन्दीश्वर उवाच तद्दर्शन प्राप्त विज्ञान विप्रकानी ज्ञात काम विशेषेण प्रोचे भिक्षुतुशिव भिक्षुवर् उवाच शृणु प्रीतिया विपत्नी बाल्सा पुरे सर्वन्सु भक्षती तत्व नघि सुतो से शिवभक्त धीमता अय सत्यरथ सुधर्भ ही तृण सतरथो राजता साल्वणे पर तत्पत्नीशिशुभव्यग्र निय स्वगृहासुतन चैनम सामयाता प्रगेत्री सुवतीर्णाषया घृस्ता ग्राहेण दीता नंदीश्वर उवाच् तत्पितो संगरे श्रृति तनमात्रे मरणं ग्राहात् सर्वं तस्यै निवेदयत् अतसा ब्राह्मणी चैव विस्मिताति मुनीश्वर पुनः अपप्रक्षतम् भिक्षुं ज्ञानिनं सिद्धरूपकम् ब्राह्मणं वाचः स्राज्ञोऽस्य पिता भिक्षो वरभोगांतरैव हि कस्माच्छालवैसु तस्मात् कस्माच्छालवैश्वरिपुभि स्वल्पे हे विघाति कस्त शिशुर्माता ग्रहेणा सुभक्षिता कस्मादनाथो जा विबंधु जन्मता कस्मासु तो ममीयुदरिद्रो हि भिक्षुक भविक सुखं भिक्षो पुत्रुरनुर्वद नंदीश्वर उवाच इति तस्या वचा श्रुत्वा स भिक्षु परमेश्वरः विप्रपत्न्या प्रसन्नात्मा प्रोवाच विसंस्थतां भिक्षुवर्य उवाच विप्रपत्निविशेषेण सर्वप्रश्नान् वदामि ते शृणुत्वं सावधानेन चरित्रमिदमुत्तमम् अमुष्यबालस्य पिता स विदर्भमहीपतिः पूर्वजन्मनि पाण्ड्योऽसौ बभूव नृपसत्तमां स सैव नृपतिर्धर्मात् पालयन्निखिलां महीं स्वप्रजारञ्जयामास सर्वोपद्रवनासनः कदाचित् स हि सर्वे सम्प्रदोषे पर्यपूजयत् त्रयोदश्यां निराहारो दिवा नक्तभृते शिवम् तस्य पूजयता शम्भुं प्रदोषे सम्रते, महान् शब्दो बभूवाथ विकटा सर्वथा पुरे सोत राजा त्यक्तशिवार्चना रिप्वागमनसङ्कातो निर्ययौ भवनाद् बहिः एतस्मिन्नेव काले तु तस्यामात्यो महाबलि गृहीतशस्त्रसामन्तो राजान्तिकमुपाययौ तं दृष्ट्वा शत्रुसामन्तं महाक्रोधेन बिह्वलः अविचार्य बृशन्तस्य शिरश्छेदमकारयत् असमाप्ये स पूजां तामसुचिर्नष्टधीर्नृपः रात्रौ सुप्रीत्या भोजनं नष्टमङ्गलः विदर्भेशो भवद्राजा जन्मनीह शिवभ्रति शिवार्चनान्तरायेण परैर्भोगान्तरे हतः तत्पुत्रो यः पूर्वभवेशोऽस्मिन् जन्मनि तत्सुतः अहमेव हतैश्वर्या शिवपूजा व्यतिक्रमात् अस्य माता पूर्वभवे स पत्नीं छत्मनाहरत् भक्षिता तेन पापेन ग्राहेणास्मिन् भवेहि सा एषा प्रवृत्तिरे तेषां भवत्यै परिकीर्तिता अनर्चिता शिवा भक्त्या प्राप्नुवन्ति दरिद्रताम् एष ते तनया पूर्वजन्मनि ब्राह्मणोत्तमा प्रतिग्रहैर्वयो निन्देन य सुकर्मभिः अतो दारिद्र्यमापन्ना पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं शङ्करं व्रज एताभ्यां खलु बालाभ्यां शिवपूजाभिधीयताम् उपवीतानन्तरं हि शिवाश्रेया करिष्यति नन्दीश्वर उवाच इति तामुपदिश्याथ भिक्षुभर्यतनुशिवः स्वरूपं दर्शयामास परमं भक्तवत्सलः अथ सा विप्रभनिता ज्ञात्वा तं शङ्करं प्रभुं स्वप्रणम्यहितुष्टा भप्रेम्णा गद्गदया गिरा तथा सा भगवान् शम्भुर्घृतभिक्षुतनुर्धृतं पश्यन्त्या विप्रपत्न्यास्तु तत्रैवान्तरधीयत अथ तस्मिन् गते भिक्षौ विश्रब्धा ब्राह्मणी च सा तमर्भकं समादाय सस्वपुत्रा गृहं ययौ एकचक्राहुये रम्ये ग्राम्ये कृतनिकेतना स्वपुत्रं च वरान्यैश्च व्यवर्धयत् ब्राह्मणै कृतसंस्कारौ कृतोपनप्यनौ च तौ बभृधाते सुगेहे च शिवपूजनतत्परौ तौ साण्डिल्यमुनेतातनिदेशानियमस्थितौ प्रदोषे चक्रतो शम्भो पूजां कृत्वा भृतं शुभं कदाचिद्विजपुत्रेण विना सौ द्विजनन्दना नद्यां स्नातुं गता प्राप निधानकलशम्बरम् एवं पूजयतु शम्भो राजद्विजकुमारयो सुखेनैव वितिराय तयोर्मासचतुष्टयम् एवमर्चयतु शम्भुं भूयोऽपि परया मुदा संवत्सरो व्यतिरायाय तस्मिन्नेव तयोर्गृहे संवत्सरे व्यतिक्रान्ते स राजतनयो मुनि गत्वा वनान्ते विप्रेण शिवस्यानुगृहाद् विभो अकस्मात् आगतां तत्र दत्ता तज्जनकेनः विवाह्य गन्धर्वसुतां चक्रे राज्यमकण्टकम् या विप्रवनिता पूर्वं तम पुष्णास्वपुत्रवत् सैव माता भगवत्तस्य स भ्राता द्विजनन्दनः इत्थमाराध्यदेवेशं धर्मगुप्ता भया स वै विदर्भविषये राज्ञातया भोगं चकारः भिक्षुवर्यावतारस्ति वर्णितश्च मयाधुना शिवस्य धर्मगुप्ताभवनृपबालसुखप्रदः एतदाख्यान मनगं पवित्रं पावनं महत् धर्मार्थ काम मोक्षाणां साधनं सर्वकामदं य एतत् श्रृणुया नित्रं श्रावयेद्वा समाहितः स भुक्ते अखिलान् कामान् सोन्ते शिवपुरं व्रजेत् इति श्री शिव महापुराणे शतरुद्र संहितां भिक्षुवर्याह्व शिवावतार चरित्रवर्णन नामैकत्रिंशोऽध्यायः अथ व द्वांशोध्याराविवतार नंदीश्वर उवाच शृणुता प्रवक्षा शिव से परमात्म सुरेशरावता दौम्याग्रज हिताव्रपदसुता धीमानुपमु सता प्रिया जन्म संसिद्धा प्राप्त मुनिकुमता उवासमग्रहे सार सुरे बही उपमुर्व्याग्रपा शत दरीद्रस्य देवता कदाच छेर मत्त्यल्पं पीतवान् याचे मातरं प्रित्या बहुसो दुग्ध लालसा तक्षत्वा तन्माता च तपस्सुनी सान्ता प्रविश्य ततदा सुभोपायम रचत उनछव्रित तरजितान बीजान पिष्ट्वा लोढ्य जलेनतां उपलाल्यश्रितं तस्मै सा ददौ कृत्रिमं पय पीत्वा च कृत्रिमं दुग्धं मात्रा दत्तं स बालकः नैतक्षीरमिति प्राह मातरं चारुदत्पुनः श्रुत्वा सुतस्य रुदितं प्राहसा दुःखिता सुतं सम्मार्जनेत्रे पुत्रस्य कराभ्यां कमलाकृतिः मातुवाच क्षीरमत्र कुतोऽस्माकं वने निवसतां सदा प्रसादेन विनाशं भोपय्या प्राप्तिर भवेत् नहि पूर्व जन्मनि यत् क्रत्यं शिवमुद्दस्य हे सुत तदेव लब्ध्यते नूनं नात्र कार्या विचारणा इति मातृवचा श्रुत्वा व्याघ्रपादे स बालकः प्रत्युवाच विशोकात्मा मातरं मातृवत्सला सोकेना लल्मिमं माता संबुर्यद्यस्ति शंकरः तेजसोकं महाभागे सर्वं वद्रं भविष्यति तृणुमावचो मेद्य महादेवस्ती चेत क्वचि चिराद्वा हचिराद्वा क्षीरोदम साधयाम्य हहमें नंदीश्वर उवाचितुक्ता शिशु प्रीत्या शिव मे स्दी च विसृजताणम्य तपाकर्त प्रचक्रमेमत्पर्व हिमवत्वत गता वायुभक्षा समाहिता प्रासादं कृत्वा लिंगं च मृण्मयं तत्रा वायशिवं साम्बं भक्त्या पञ्चाक्षरेणः पत्रपुष्पादिविर्वह्न्यै समानर्च शिशुशवै ध्यात्वा शिवं च तं साम्बं जपन् पञ्चाक्षरं मनुं समभ्यर्च चिरं कालं च चार परमं तपः तपसा तस्य बालस्य ह्युपमन्योर्महात्मनः चराचरं च भुवनं प्रदीपितमभुन्मुने एतस्मिन्नन्तरे शम्भुर्विष्णवाद्यैः प्रार्थिता प्रभो परीक्षितुं च तद्भक्तिं सक्ररूपो भवत्तदा शिवा सचेश्वरूपा स्वरूपा भूद्गणा सर्वे भवन् सुरा ऐरावतगजो नन्दे सर्वमेव च तन्मयं तथा साम्ब शिवा शक्रस्वरूपा सगणो धृतम् जगामानुग्रहं कर्तुमुपमन्योस्तदाश्रमं परीक्षितुं च तद्भक्तिं चक्ररुपधरोहरः प्राहगम्भीरया वाचा बालकं तं मुनीश्वर सुरेश्वर उवाच तुष्टोऽस्मि ते वरं ब्रूह्य तपसानेन सुभ्रत ददामि चेक्षितान् कामान् सर्वान्नात्रास्ति संशय एवमुक्ता सवैतेन चक्ररूपेण शम्भुना वरयामि शिवे भक्तिमित्युवाच कृताञ्जलिः तन्निशम्यहरि प्राह मां न जानासिलेखपं त्रैलोक्याधिपतिं चक्रं सर्वदेव नमस्कृतं मद्भक्तो भव विप्रर्षे मामे वाच वार्चयत् सर्वदा ददामि सर्वभद्रं ते त्यजरुद्रं च निर्गुणं रुद्रेण निर्गुणे नालं किं ते कार्यं भविष्यति देवजाति बहिर्भूतो यापि साचत्वमागता नंदीश्वर उवाच तक्षुत्वा समुने पुत्रो जपन पंचाक्षरं मनुं मन्यमानो धर्म विघ्नं प्राहतं कर्तुमागतं उपमन्युरुवाच तोयैवं कथितं सर्वं भवन भव निंदारते न वै प्रसंगाद्देवदेवस्य निर्गुणत्वं पिशाचता तम नजाना शिव हिरुद्रम सर्वदेवेश्वरेश्वरम् ब्रह्म विष्णुमहेशानाम् जनकम् प्रकृते परम् सत्सत्यक्तम् अभ्यक्तम् यमाहुर ब्रह्मवादिनां नित्तमेकम् में नित्तमेकम् में नकम्चा वरम् तस्माद् ब्रह्मो यमुसा यमु यमुस तत्व वरम तस्णोम्यहम नास्ति संभो परम तत्व कारण ब्रह्म विश्वादिदेवा श्रेष्ठ विभो नहम वृणे वरम्व न पिवा न्यस्मादमरापे शंको वरदस्त मे बहुना कि मुक्त न व् तत्व मत सुखम न प्रार्थये रण्यं देवादिकं स्फुटं मद्भावं तृणुगोत्रारे मया द्यानुमितन्द्विदं भवान्तरे कृतं पापं श्रुता निन्दा भवस्य चेत् श्रुत्वा निन्दां भवस्यात् तत्क्षणादेव सन्त्यजेत् स्वदेहं तन्निहत्यासु शिवलोकं स गच्छति आस्तां तावन्ममे क्षीरं प्रति सुराधम निहत्तेताम सिवास्त्रेणा तेजाम तेजामे इतत् कलेवरम् नंदीश्वर उवाच एव मुक्तो पमन्युस्तम मरतुम् व्यवसिता स्वयं छेरेवाञ्चामपि त्यक्त्वा निहन्तुं सक्रमुद्यता भस्मादाय तदा धारा दघूरास्त्राभिमन्त्रितं विस्रज्य सक्रमुद्दिस्याननादसंमुनिस्तदा स्मृत्वा श्रेष्ठपदद्वन्द्वं स्वदेहं दग्धुमुद्यतः आग्नेयीं धारणां बिभ्रद् उपमन्युरवस्थितः एवं व्यवसिते विप्रे भगवान् चक्ररूपवान् वारयामाससौम्येन धारणं तस्य योगिनः तद्विसृष्टमघोरास्तं नन्दीश्वरनियोगतः जगृहे मध्यता क्षिप्तं नन्दी शङ्करवल्लभं स्वरूपमेव भगवानास्थाय परमेश्वरः दर्शयामास विप्राय बालेन्दुकृतशेखरं क्षीरार्णवसहस्रं च दध्यादे अर्णवं तथा भक्षभोज्यार्णवं तस्मै दर्शयामास स प्रभो एवं स ददृशे शम्भुरदेव्या सार्धं वृषोपरि गणेश्वरैस्त्रिशूलाद्यत्रैरपि संवृतः दिविदुन्दुभयो नेदो पुष्पवृष्टिपपातः विष्णुब्रह्मेन्द्रप्रमुखैर्देवैश्छन्नाधिशोधस अथोपमन्युरानन्द समुद्रोर्मिभिराभृतः पपात पपातंडवद भूमौ भक्तिनम्रेण चेतसा एक तस्म भगवान्ेहिशीति सहूय मूर्ध्याग्रा दद वरा शिउ उच वत्सोपमोष तुदाचरण तोरा दृढ़भक्त सिर्शे मैया जिज्ञासी तो धुना भक्षभोगान्यथा कामं बान्धवैर्भुक्ष सर्वदा सुखी भव सदा दुःखनिर्मुक्तो भक्तिमान् मम उपमन्यो महाभाग तवाम्बैशाहि पार्वती मया कृतो यद्य कुमारस्तं सनातनं दुग्धद्याज्ञमधुन्ना मरणवाश्च सहस्रसा भक्षभोज्यादिवस्तुना म वर्णवाश्चाखिलास्तथां तुभ्यं दत्ता मया प्रीत्या त्वं गृहिणीष्व महामुनि अमरत्वं तथा दत्तं गाढपत्यं च शाश्वतम् पिताहं ते महादेवो माता ते जगदम्बिका वरान् वरय सुप्रीत्या मनोभिलसितान् परान् अजरश्चामरश्चैव भव दुःखवर्जितः यशस्वी वर्तेजस्वे दिव्यज्ञानी महाप्रभो अथ शम्भो प्रसन्नात्मा स्मृत्वा तस्य तपो महत् पुनर्दशवरान् दिव्यान्मुनयेहुपमन्यवे मृतं पाशुपतं ज्ञानं मृतयोगं च तत्त्वतः ददौ तस्मै प्रवक्तृत्वं पाटवं च निजं पदम् एकं दत्त्वा महादेवाकराभ्यामुपगृह्यतम् मूर्ध्नाघ्राय सुतस्तेयमिति देव्यै निवेदयत् देवी च शृण्वती प्रीत्या मूर्ध्निदेशे कराम्भुजं भिन्नस्य प्रददौ तस्मै कुमारपदमक्षयं क्षीराब्धिमपि साकारं क्षीरस्वादुकरो दधि उपास्थाय ददौ तस्मै पिण्डीभूतमनस्वरं योगैश्वर्यं सदा तुष्टं ब्रह्मविद्यामनस्वराम् समृद्धि परस्म ददुष्टमानस सोपि लरान दिव्यान कुकुमस्था तस्िवाच्च तैचा भवत् तथा प्रसन्न चेतस्का सुणम्यताजलि यहाँ चे प्रीता देंवेवान्महश्वरा उपमुर्वाच प्रसीदेव प्रसीद, देव प्रसीद परमेशर स्वभक्ति दे पर दिव्य दिव्यामचारिणी श्रद्धा देहि महादेव स्वंधिषु मे सदा स्वदा परम स्नेसा च सर्वदा नंदीश्वर उवाच एवं मुक्ता प्रसन्ना हर्ष गगदया महादेव मुपमनुर्दुजोत्तम एवमुक्ता शिवस्तेन सर्वेषां शृण्वतां प्रभो प्रत्युवाच प्रसन्नात्मोपमन्युं सकलेश्वरः शिव उवाच वत्सोपमन्यो धन्यस्त्वं मम भक्तो विशेषतः सर्वं दत्तं मया ते यद्वृत्तं भवता नघ अजरश्चामरश्च त्वं सर्वदा दुःखवर्जितः सर्वपूज्यो निर्विकारि भक्तानां प्रवरो भव अक्षया कुलं गोत्रं च ते सदा भविष्यति द्विजश्रेष्ठमयि भक्तिश्च शाश्वती सान्निध्यं चाश्रमे नित्यं करिष्यामि मुनि तव तिष् तिष्ठवत्स यथा कामं नोत्कण्ठां च करिष्यसि नन्दीश्वर उवा च एव मुक्ता च भगवत् तस्मै दत्वा वरान् वरान् सगणा च गणा सद्यस्तत्रैव उपमान्यो प्रसन्नात्मा प्राप्य शंभोर्वरान वरान जगाम जननी स्थान मात्रे सर्वम वर्णयत तक्षुत्वा तस्य जननी महाहर्षम वापसा सर्वपूज्यो भवत्सोपि सुखम प्रापाधिकम सदा इत्थम ते वर्णितस्तात शिवस्य परमात्मना सुरेश्वरावतारो हि सर्वदा सुखदा सताम इदं आख्यान मनकं सर्वकामफलप्रदं स्वर्गम यसस्य मायुष्यं मुक्तिमुक्तिप्रदं सतां या एतत् श्रुणुयात् भक्त्या श्रावयद्वा समाहिता ए सर्व सुखं भुक्त्वा सुन्ते शिवगतिं श्री शिव महापुराणे तृतीयं चतुरुद्रसंगितां सुरेशुराख्य शिवावतारः शिवावतार चरित्रवर्णनं नाम द्वादशत्रिनसो अध्याय अत्रयस्त्रिनसो ब्रह्मचारी शिवावता नंदीश्वर उच सनत्कुमु प्रीत शिव से परमात्म अवतरम शृणु बिर्जिला हम सुपावन पुरा सती दक्षक तिक्त पितर्मखे सुपिनादृता जग्रे मेनायाम भूधरा साहने गहनेर तीपेशु विमल तपा शङ्करं पतिमिच्छन्ति सखेभ्यां संयुता शिवा तत्तपासु परीक्षार्थं सप्तर्षेन् प्रैषयक्षिवा तपास्थानं तु पार्वत्या नानालीलाभिशारदा ते गत्वा तत्र मुनया परीक्षां चक्रुराधरात् तस्यासु यत्नतो नैव समर्था शिभमश्च ते तत्रागत्य शिवं नत्वा वृत्तान्तं च निवेद्य तत् तदाज्ञां समनुप्राप्य स्वरलोकं जग्मुराधरात् गतेसु तुम मुनिष् स्वस्थ शंकर स्वयं परीक्षि शिवा वृत्त मैक्षतिक प्रभु सुप्रसन्नतस्तपस्वीक्षा शमनादयमीश्वरा ब्रह्मचर्यस्वरो तदाभुतरा प्रभु अतीवस्थ विरोप्रदेहधारीजसा मनसा हृष्टो दंडी छत्री क्षत्रिमहोज्वला द्रत्तैवम जाटिलम रूपम जगामागिरिजावनम अति प्रीतेयुता संभो शंकरो भक्तवत्सला तत्रापस्य स्थितां देविम सखेवि परिवारितां वेदिको परिशुद्धात् बा सिवामि विदु बला कलाम संभुर निरीक्षतां देवं ब्रह्मचारी स्वरूपवान उपकंठम यौ प्रीत्याचोत्म चोत्मुखो भक्तवत्सला आगतं ब्रह्माडं अंगे सा तदा दृष्ट्वा ब्रह्माण्डं तेजसाद्भुतम् अङ्गे सुलोमसं शान्तं दण्डचर्मसमन्वितं ब्रह्मचर्यधरं वृद्धं जटिलं सक अपूजयत् परप्रीत्या सर्वपूजोपहारकैः तथा सा पार्वती देवी पूजितं परया मुदा कुशलं पर्यप्रक्षन् प्रक्षत्तं ब्रह्मचारिणमादरात् ब्रह्मचारीश्वरूपेण कष्टं हि कुत वनं इदम्बरं भासयसि वद्वेदविदाम्बर नन्दीश्वर उवाच इति पृष्टस्तु पार्वत्या ब्रह्मचारी स वै द्विजा मृत्युवाच द्रुतं प्रीत्या शिवाभावपरीक्षया ब्रह्मचार्य उवाच अहमिच्छाभिगामी च ब्रह्मचारी द्विजश्च वै तपस्वी सुखदोन्येषामुपकारी न संशया नंदीश्वर उवाच इत्युक्ता ब्रह्मचारी शंकरो चा भक्तवत्सल च गोपायन रूपमात्मनः ब्रह्मचार्य उवाच किंब्रवी महादेवी कथनीय न महानर्थकरं वृत्तं दृश्यते विकृतं महत् वयसि सद्भोग साधने महोपचार महोपार का तपि काशी तनया किथम विजने वने तप्श्चरसी दुर्धर्ष मुनि उवाच इति तद्वन श्रुवा प्रहस्य परमेश्वरी उवाच वचन प्रीत्या ब्रह्मचारिणमुत्तम पावतवाच श्रृणु विप्र मखिलं मुने जन्म मे भारत वर्षे सांप्रतम हिमवद्रहे पूर्व दक्ष ग्रहे जन्म सती शंकर कामिनी योगेन त्यक्त देहाहम ताते न पतिनिंदिना अत्र जन्म नि संप्राप्ता सुपुंडेन शिवो द्विज मं त्यक्ता भस्म सात्वा मन्मथम स जगा महा। प्रयाते शंकरे तापाद्रीडिता हम पितुर्गृहा आगक्षम तपसे गुरुवाक्य संयता मनसा वचसा कर्मणा पतिभावता सत्यं ब्रवीमिनो सत्यं संवृता शङ्करो मया जानामि दुर्लभं वस्तु कथं प्राप्यं मया भवेत् तथापि मनसौत्सुक्यात् तप्यते स मे तपोधुना हित्वेन्द्रप्रमुखान् देवान् विष्णुं ब्रह्माणमप्यहं पतिं पिनाकपाणिं वै प्राप्तुमिच्छामि सत्यतः नंदीश्वर नंदीर उचनम शुवा पार्वत्या हि सुनश्चित मुनेश जटिलो रुद्रो बिहसवा क्यमब्रवीत जटिल उवाच हिमाचलसुते देवी का बुद्धिस्वीता विबुधा हिवा कौशि विपुल तपा जानम्य हम चम रुद्रम तृणुत प्रदधमी ते रुद्रो हि विटाधर एकाकी च सदा नित्यं विरागी च विशेषता तस्मात् त्वं तेन रुद्रेण मनोयोक्तुं न चार्हसि सर्वं विरुद्धरूपादि तव देवी हरस्य च मह्यं न रोचते हे तद् ईक्षसि तथा कुरु नन्दीश्वर उवाच इत्युक्त्वा च पुनः रुद्रो ब्रह्मचारी स्वरूपवान् ब्रह्मचारीस्वरूपवान् निनिन्दबौधात्मानं तदग्रेतां परीक्षितुं तछ्रुवा देवी विप्रवाक्यम दुरासद प्रत्युवाच महाक्रुद्धा शिव निंद परम परंतो कशिध्यो सकल ज्ञात दृश्यते धुना ब्रह्मचारी स्वूपेण धूर्त आगता शिव निन्द मूढ़ थया मनुरभन्म शिव झनजानशी शिवा तम ही बहिर्मुखा तत्पूजा चक्रतायन में तस्माता प्युता भवम्‌ शिवनिंदाम करोति ही तत्त्वम् अज्ञाये यह पुमान् आजन्म संचितम् पौंडम् तस्माभस्मी भगत्यता शिव विद्वेषिनम् स्पृष्ट्वा प्रायसचितम् समाचरित् रीरेदुष्टत्या प्रोक्तम् अहम् जानामि संकरम् निश्चयेन न विज्ञता शिव इव परा प्रभु यथा तथा भवे दरुद्रो मायाया बहुरूपवान् मामाविष्ट प्रदोत्यंतम निर्विकारा सताम प्रिया नंदीश्वर उवाच इत् त्वस्ते शिवा देवी शिव तत्त्वम जगादसा यत्र ब्रह्मा यत्र ब्रह्म तपा रुद्रा तदाकर्णवचो दिव्या ब्रह्मचारी सवै दिज पुनर्वचमादात यद प्रचक्रमे प्रोवाच गिरीजा तबस्वी विजया ध्रुत शिवासक्त मनोवृत्ति शिवनिन्दा मुखी गिरीजोवाच वारणीया प्रयत्न हि हिद्व पुनर्वक्तु मना पुनर्वक्तु पुनर्वक्त मनाश्चा करिष्यति न केवलं भवेत् पापं निंदा कर्त शिव से ही यो वै शृणोति तंदा पापभाक्स भवदी शिव निंदा करो वद्या शिव किंक ब्राह्मणश्चे अयम दुष्टा पुनर्निंद क्यिवे ब्राह्मण्वाद्यज्योदृश्य स्थल में त्रुत मिथ्वासों नेत्र यथा संभाषण न सीदुषा पुनः नंदीश्वर उवाचितुक्ताचो मैं पदम् उ क्षिप्यति मुनि असौ तावक्षिवा साक्षादालम्बे पटं स्वयं कृत्वा स्वरूपं दिव्यं च शिवाध्यानं यथा तथा दर्शयित्वा शिवायैताम् उवाचा शिवः शिव उवाच कुत्र त्वं यासि मां हित्वा न त्वं त्याज्या मया शिवे मया परीक्षिताऽसि त्वं दृढभक्तासि मे नघे ब्रह्मचारिस्वरूपेण भावमिक्षुस्त्वदीयकं तवोपकण्ठमागत्य प्रावोचं विविधं वचः प्रसन्नोऽस्मि दृढं भक्त्यासि मे तव विशेषतः चित्तेऽप्सितंबरं ब्रूहि नादेयं विद्यते तव अद्य प्रेमनिर्भरि कृतोऽस्मि तव सौन्दर्यात् क्षण एको युगायते त्यज्यतां च त्वया लज्जा मम पत्नी सनातनी एहि प्रिये त्वया साकं ध्रुतं याज्ञी सुखं गिरिम् इत्युक्तवति देवेशे शिवा ते मुधुमापसा तपो दुःखं तु यत्सर्वं तज्जहौ धृतमेवहि तथा पृष्टा सा दृष्ट्वा दिव्यरूपं शिवस्य तत् प्रत्युवाच प्रभुं प्रीत्या लज्जया लज्जयाधोमुखे शिवा शिवोवाच यदि प्रसन्नो देवेश करोषि च कृपां मयि पतिर्मे भवदेवेश इत्युक्ता शिवया शिवः नंदीश्वर उवाच गृहीत्वा विधिवत्पाणिं कैलासंसतया ययौ पतिं तं गिरिजा प्राप्य देवकार्यं चकारसा इति प्रोक्तस्तु ते तातब्रह्मचारीस्वरूपकः शिवावतारो इमया शिवा भावपरीक्षकः इदमाख्यान मनकम् परमव्यारितम् मया य एतच्छणुयात् प्रीत्या च सुखे गतिमाप्नुयात् इति चतुर शीत्यावतारः श्री सी इति श्री शिव महापुराणे तृतीययायाम सतरुद्रसंगितायां ब्रह्मचारी शिवावतार वर्णनं नाम त्रयस्त्रिंशोऽध्यायः ओम नमः शिवाय